ఆంజనేయాయ నమః. నువ్వు ఇట్లా పట్టుకో దోషి ఇట్లా పట్టుకుంటే చెయ్యి సందుల నుంచి పోతుంటది తను పోసినా కొద్ది तच्चं येना वृणेमहे ज्ञातं यज्ञाय ज्ञातं यज्ञमदयं दैवे सस्तनः सस्तर्मानशभ्यः वर्धन्तिकातं वेदजोषन्नास्तद्विभरे अंशां दृश्यां सहस्रशीर्षः पुरुषः सहस्राक्षं सहस्रवान् सभोमं विश्वतो अत्यधिष्ठं दशाङ्गलं पुरुषये वेदको सर्वं यद्भाता यद्यपव्या अतामृतः शेषानः निरमेन्नातिरोहरे एतवानस्यं महिमान् नतोऽध्यायञ्चं पुरुषः पदोऽस्य विश्वमोदाने त्रिपादस्यामृतं निदहे त्रिपादोद्दानदे पुरुषः पादोऽस्येवान् भवत्पुरुषः तच्चित्रेण अविशान् अमुं मनिषाणा सर्वं मनिषाणा सत्यं मनिषाणा अंशान् दृश्यान् देहे यो मेधावे ब्रह्मणं वेदं नागच्छन्तं महोत्पलो उत्तरङ्गार्यधार्यो प्रज्ञात्रोत्पूरः वेदाहमन्तं परशो महान्तं आदित्यवर्णं तमसः परस्तात् अयोन्याद्यारङ्गते गृह्णन्तो षण्णारुरक्रमः सत्यां ध्यायते नित्यं स योगियोगिनान्वरा नमो व्रातपदये प्रथमपदये द्वितीयपदये तृतीयपदये चतुर्थपदये पञ्चमपदये नमो नमः नमो तनन्ताय मूर्तये सहस्रनाम्ने शिरोरमाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारि नमः జామలు రాలే అరటి పళ్ళు కడిగేయాలి జామకాయలు కడిగేయాలి కానీ కడి రాలి అది కడిగేస్తుంది కానీ అది కడిగేస్తుంది దాని వస్తూ ఒకటేసారి చెప్తా